श्रीयंत्रोद्धारक हनुमतिस्तोत्रम् नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चं सन्निभं पीतवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियन्तमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षमणोपेतं स्वर्णपीठविराजितं 63 कोटिबीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जन शब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वै दृढमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादाहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयुथपं किङ्करः सर्वदेवाढ्या जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः सभक्ति सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यशक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमाशाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चं सन्निभं पीतवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियन्तमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं 32,00,000मणोपेतं स्वर्णपीठविराजितं 63 कोटिबीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जन शब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वै दृढमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादाहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयुथपं किङ्करः सर्वदेवाढ्या जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः सभक्ति सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यशक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं
स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमाशाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चं सन्निभं पीतवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियन्तमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षमणोपेतं स्वर्णपीठविराजितं 63,000,000बीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जन शब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वै दृढमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादाहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयुथपं किङ्करः सर्वदेवाढ्या जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः स भक्ति सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यशक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमाशाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चं सन्निभं पीतवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियन्तमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षमणोपेतं स्वर्णपीठविराजितं 63,000,000बीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जन शब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वै दृढमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादाहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयुथपं किङ्करः सर्वदेवाढ्या जानकीनाथस्य किङ्करं
वासिनं चक्रतीर्थस्य दक्षिणस्तगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः स भक्ति सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्येशशक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमाशाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चं सन्निभं पीतवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियन्तमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षमणोपेतं स्वर्णपीठविराजितं 63,000,000बीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जन शब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वै दृढमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादाहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयुथपं किङ्करः सर्वदेवाढ्या जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्तगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः स भक्ति सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्येशशक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमाशाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चं सन्निभं पीतवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियन्तमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षमणोपेतं स्वर्णपीठविराजितं 63,000,000बीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं
प्रभञ्जन शब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वै दृढमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादाहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयुथपं किङ्करः सर्वदेवाढ्या जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः सभक्ति सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यशक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमाशाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चं सन्निभं पीतवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियन्तमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षमणोपेतं स्वर्णपीठविराजितं 63,000,000बीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जन शब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वै दृढमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादाहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयुथपं किङ्करः सर्वदेवाढ्या जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः सभक्ति सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यशक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमाशाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चं सन्निभं पीतवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियन्तमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं
कुण्डलादिविराजितं द्वात्रिंशल्लक्षमणोपेतं स्वर्णपीठविराजितं 30,00,00,000बीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जन शब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वै दृढमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादाहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयुथपं किङ्करः सर्वदेवाढ्या जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः सभक्ति सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यशक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमाशाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापः प्रमुच्यते नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चं सन्निभं पीतवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियन्तमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षमणोपेतं स्वर्णपीठविराजितं 30,00,00,000बीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जन शब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वै दृढमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादाहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयुथपं किङ्करः सर्वदेवाढ्या जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः सभक्ति सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यशक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमाशाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स
स याति नरकं ध्रुवं। यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चं सन्निभं पीतवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियन्तमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षमणोपेतं स्वर्णपीठविराजितं 63,000,000बीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जन शब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वै दृढमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादाहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयुथपं किङ्करः सर्वदेवाढ्या जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः सभक्ति सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यशक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमाशाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चं सन्निभं पीतवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियन्तमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षमणोपेतं स्वर्णपीठविराजितं 63,000,000बीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जन शब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वै दृढमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादाहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयुथपं किङ्करः सर्वदेवाढ्या जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः सभक्ति सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यशक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं
व्यासतीर्थ यतीन्द्रेण पूजितं च विधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं क्षणमाशाभयन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं। यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं। श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते। इति श्री हनुमत्स्तोत्रं सम्पूर्णम्।